ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन। आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। One second, यथा Bhagini. Sukham va yadi va dukkham. स योगी परमो मतः। Continue, Bhagini. स योगी परमो मतः। श्रीभगवानुवाच स योगी परमो मतः। Arjuna अर्जुन uvacha. अयदिशत् करेक्ट् भगिनि No, yoyam यो यो yogas. यो यस् योऽयं योगस्थया प्रोक्तः साम्येन मधुसूदन तस्याहं निग्रहं मन्ये That is etas, etas. एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण भ्रमादिफलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। One second, Bhagini. Sukhena brahma samsparsham. अत्य सुखेन सुखेन अत्यन्तं सुखमश्नुते Yes. अत्यन्तं Continue. सुखमश्नुते श्री अत्यन्तं श्री भगवानुवाच Sarvabhutastha. सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र समं पश्यति योऽर्जुन तस्य Sarvam chamayi pashyati. सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। करेक्ट भगिनी इदे? Yes, Bhagini. One second. Veti yatra na chaivayam. चलति तत्त्वतः यं Yes. लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः सुखेन ब्रह्म No, you continue, Bhagini. Yam lathva. यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचार्यते तं विद्या दुःखसंयोगवियोगं योगसंज्ञितं सनिश्चयेन योक्तव्यः योगी तं विद्या दुःखसंयोगवियोगं योगसंज्ञितं सनिश्चयेन योक्तव्यः योगो निर्विण्णचेतसा संकल्प प्रभवान् कामान् सर्वान् Samsiddhau kuru nandana. सिद्धो कुरु नन्दन संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव क्रियते ह्यवशोऽपि सः जिज्ञासुरभियोगस्य शब्दः ब्रह्मादिवर्तते प्रयत्नात्यतमानस्तु योगी संसिद्धकिल्बिषः अनेकजन्म संसिद्धः ततो याति पराङ्गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन योगी
One second. Sampreksya nasikagram swam. दिशश्चलति तत्त्वतः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चलति नासिकाग्रं स्वं दिशश्चलति तत्त्वतः Dishashchanavalokayan. one more time भगिनि Dishashchanavalokayan. अवलोकयन् प्रशान्तात्मा विगतभीः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत मत्परः युञ्जन्नेवं सतात्मानं योगी नियतकल्मषः सुखेन तथा मानापमानयोः अमानापमानयोः ज्ञानविज्ञानतृप्तात्मा करेक्ट भगिनी करेक्ट कंटिन्यू तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रारुदासीन मध्यस्थ द्वेष्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी नह्यसन्न्यस्तसङ्कल्पः संयतसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुने योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हि धन्यवादः भगिनी नमस्ते भगिनी नमस्ते भगिनी यू कैन स्टार्ट भगिनी ओम श्री परमात्मने नमः अथ श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः आत्मसंयमयोगः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन जस्ट अ मोमेंट भगिनी योगो निर्विण्णचेतसा योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः न चाति स्वप्नशीलस्य न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा निरग्निर्न चाक्रियः निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम्
एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोहं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमान् कां गतिं कृष्ण गच्छति कां गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः विनियम्य समन्ततः विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतद् आत्मन्येव वशं नयेत् त इत्युच्यते तदा युक्त इत्युच्यते युक्त इत्युच्यते तदा यस् युक्त इत्युच्यते युक्त इत्युच्यते तदा निःस्पृहः सर्वकामेभ्यः निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्तः नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति वन् सेकेण्ड् भगिनि नात्युच्छ्रितं नातिनीचं नात्युच्छ्रितं नातिनीचं शैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये मद्गतेनान्तरात्मना योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धा श्रद्धावान् भजते यो मां समे युक्ततमो मतः थैंक यू भगिनी वेल रिसाइटेड थैंक यू धन्यवादः महोदय नमस्ते। यू कैन स्टार्ट महोदय ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते महोदय यदा युञ्जन् हीनेन्द्रिय युञ्जन्नेवं सदात्मानं युञ्जन्नीवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति
नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनस्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन Just a moment. युक्ता आत्मन्येवावतिष्ठते यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं Can you please repeat it? पश्यन्नात्मनि तुष्यति No, this is आत्मन्येवावतिष्ठते. Sorry, तिष्ठते. यथा Yes. दीपो निवातस् One यथा दीपो more line is there निवातस्थः actually. यदा Sorry? विनियतं चित्तम् sorry यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्थः नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्र चैवात्मना चैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानम् सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र वायोरिव सर्वं सुदुष्करम् श्रीभगवानुवाच श्रीभगवानुवाच असंशयं महाबाहो Yes, दुर्मनो continue. दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना युङ्गः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच विमूढो अयति श्रद्धयोपेतः One second, Mahodaya. विमूढो ब्रह्मणः पथि त्वदन्ये संशयस्यास्य विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः त्वदन्ये संशयस्यास्य छेत्ता न ह्युपपद्यते श्रीभगवानुवाच पार्थ एतद्विदुर्लभतरम् एतद्विदुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम्
यतते च ततो भूयः समसिद्धौ कुरु नन्दन One second. कर्मेभ्यश्च पूर्वाभ्यासेन one second. तेनैव क्रियते One second, महोदय. कर्मेभ्यश्चाधिको योगी. ज्ञानिभ्योऽपि मतोऽधिकः कर्मेभ्यश्चाधिको योगी. ज्ञानिभ्योऽपि मतोऽधिकः प्रयत्नाद्यतमानस्तु No, महोदय. प्रयत्नात् योगी तपस्विभ्योऽधिको संसिद्ध योगी. किल्बिषः You start with tapasvibhyo, महोदय. ज्ञानिभ्योऽपि मतोऽधिकः तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन प्रयत्नाद्यतमानस्तु योगिनामपि योगी सर्वेषां. योगिनामपि सर्वेषां योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्तममत Yes, sir. One second. आत्मैव रिपुरात्मनः. आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः धन्यवादः महोदय. ज्ञानतृप्तात् Thank you. क्षम्यतां Keep I could practicing not like this. practice last week. No problem, महोदय. Thank you. धन्यवादः. Thank you.